Namaste devotees. Today it is Aja Ekadashi. On this auspicious day, let's listen to a very powerful Lord Venkateshwara mantra. By listening to this powerful mantra today, 1,000 times more Punyafala will be obtained. Sins of previous births will be destroyed. Protection from black magic will be obtained. Sorrows will be destroyed and financial problems will be solved. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु
प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा।
सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु
प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा।
सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे सदा